अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भारत न्यूजीलैंड देशयोः मिथः सञ्जाता मुक्तव्यापारसहमतिः। 15 वर्षेषु न्यूजीलैंड देशेन भारते $20 अर्बुद मितः निवेशः करिष्यते इति लक्ष्यं स्वीकृतम्। प्रधानमन्त्री मोदी उक्तवान् दृढेच्छा शक्तिं परस्परं महत्वाकांक्षाः च दर्शयति एतत्। निर्वाचन आयोगः अद्य प्रकाशयेत् केरल मध्यप्रदेश छत्तीसगढ़ अंडमान निकोबार इत्येतेषां मतदातृसूच्याः प्रारूपम्। मतदातारः निर्वाचनायोगस्य सूच्यां स्वनाम परिशीलयितुं भवेयुः सक्षमः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः विशेषदूतत्वेन कोलम्बो इत्यत्र सम्प्राप्तः विदेशमन्त्री डॉ एस जयशङ्करः। असौ श्रीलङ्का देशस्य राष्ट्रपतिना अन्यैः वरिष्ठप्रतिनिधिभिः सह तत्र कुर्यात् मेलनम्। दिल्लीं समेत्य समग्रे उत्तरभारते घननीहारपरा सञ्चेतना। निहारकारणेन जनजीवनमस्ति प्रभावितम्। जम्मूकाश्मीरे हिमाचलप्रदेशे उत्तराखण्डे च हिमपातः प्रवर्तमानः। महिला क्रिकेट प्रतियोगितायां भारत श्रीलंका देशयोः मिथः द्वितीया T20 श्रृंखला गता स्पर्धा विशाखापत्तने अद्य। पञ्चस्पर्धान्वितायां श्रृंखलायां भारतम् 1-0 इत्यङ्कैः अग्रेसरम्। प्रधानमन्त्री नरेन्द्र मोदी न्यूजीलैंड देशस्य प्रधानमन्त्रिणा क्रिस्टोफर लक्सन इत्यनेन सह दूरभाषया संवादं कृतवान्। उभाभ्यां नेतृभ्याम् ऐतिहासिकस्य हितकरस्य च भारत न्यूजीलैंड मुक्त व्यापार सहमति प्रक्रमस्य सफल समापनस्य संयुक्तरूपेण घोषणा कृता। ऐषमः मार्च मासे न्यूजीलैंड देशस्य प्रधानमन्त्री लक्सन इत्यसौ भारतम् आगतः आसीत्। तदारब्धं वार्ताक्रममालक्ष्य उभाभ्यामपि नेतृभ्यां परस्परं सहमतिपूर्वकं कथितं यत् 9 मासावधौ एव मुक्तव्यापारसहमतिः उभयोः देशयोः आकाङ्क्षाः इच्छाशक्तिं च द्योतयति। वस्तुतः मुक्तव्यापारसहमत्या द्विपक्षीयार्थिकसम्पृक्तिः इतोपि दृढा जायेत। निवेशप्रवाहः अपि अनेन संवर्धेत। देशयोः मिथः रणनीतिकः च सहयोगः दृढतरः भवेत्। विभिन्नक्षेत्रेषु नवोद्यमिभ्यः कृषकेभ्यः किञ्च छात्रेभ्यः अपि अनेके अवसराः सृष्टाः भवेयुः। FTA इत्यनेन अग्रिमेषु 5 वर्षेषु द्विपक्षीयव्यापारक्रमः द्विगुणितः जायेत इति नेतृभ्यां सङ्कल्पितम्। सहैव आगामिषु 15 वर्षेषु न्यूजीलैंड देशः भारते संयुक्तराज्यामेरिकीयं $20 बिलियन मितं राशिमपि निवेशयेत् इत्येतादृशः विषयः अपि समक्षम् आगतः इति। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः न्यूजीलैंड देशस्य मन्त्रिणा टॉड मैक्ले इत्यनेन सह दूरभाषया संवादं विहितवान्। संवादक्रमे उभौ नेतारौ भारत न्यूजीलैंड देशयोः मिथः जातां मुक्तव्यापारसहमतिं समादाय अपि परस्परं वर्धापनानि अयच्छताम्। एतेन सह एव पीयूष गोयलः अस्याः मुक्तव्यापारपरायाः सन्धेः सफलतायै प्रधानमन्त्रिणः नरेन्द्र मोदिनः अथ न्यूजीलैंड देशस्य प्रधानमन्त्रिणः क्रिस्टोफर लक्सन इत्येतस्य नेतृत्वस्यापि प्रशंसाम् अकरोत्। तत्रैव न्यूजीलैंड देशस्य मन्त्री टॉड मैक्ले इत्येषः अपि अस्याः सन्धेः स्वागतं कृतवान्। अपरत्र जाते मन्त्रणावधौ पीयूष गोयलः मन्त्रिणं मैक्ले इत्येतं भारतम् आगन्तुं निमन्त्रितवान् इति। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः भारत न्यूजीलैंड मुक्त व्यापार सहमतिपत्रगते संवादक्रमे उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे एषा 7मी सहमतिः अस्ति यया हि भारतस्य अर्थव्यवस्था प्रबलतरा कृता। एतस्मिन्नेव क्रमे असौ विज्ञापितवान् यत् एतादृशी सहमतिः विविधैः देशैः समं भारतस्य व्यावसायिकसम्बन्धानां विकासक्रमे महत्त्वपूर्णां भूमिकां निभालयति। विशेषतया तैः देशैः साकं ये भारतस्य अर्थव्यवस्थायै सहयोगिनः सन्ति इति। Congratulations to all of you and the nation under Prime Minister Narendra Modi's leadership. This is the 7th free trade agreement
all of them with developed economies, with significantly larger per capita incomes than India, demonstrating that we are expanding trade relations rapidly with countries who complement the Indian economy rather than compete with India. अग्रे तावत् पीयूष गोयलः संसूचितवान् यत् उभयोः देशयोः मिथः विहिता एषा सहमतिः शिक्षानुसन्धान नवाचार सेवादीनि क्षेत्राणि प्रबलानि करिष्यति इति। एतेन सममेव अनया सहमत्या पर्यटन क्रीडा दुग्धोत्पादनक्षेत्रेषु प्रविधिप्रयोगेण भारतीयकृषकाः लाभान्विताः भविष्यन्ति। तेषाम् उत्पादेषु गुणवत्ता उत्पादकता च अभिवृद्धा भविष्यति। फलतः च आये उल्लेखनीया वृद्धिः अपि भविष्यति इति। भारत निर्वाचन आयोगः अद्य केरल मध्यप्रदेश छत्तीसगढ़ अंडमान निकोबार द्वीप इत्येतेषां प्रारूपगतां मतदातृसूचीं प्रकाशयेत्। तावत् एतस्याः प्रक्रियायाः अन्तर्गतं मुख्य निर्वाचनाधिकारी अथ जनपदस्तरीयः निर्वाचनाधिकारी सर्वैः मान्यताप्राप्तैः राजनीतिकदलैः समम् एतस्याः प्रारूपगतायाः मतदातृसूच्याः प्रकाशितां प्रतिं विनिमयीकरिष्यतः। अनेन साकमेव अपरा सम्बद्धा प्रति एका मुख्य निर्वाचनाधिकारिणः अथ जनपदस्तरस्य निर्वाचनाधिकारिणः वेब फलके स्थापयिष्यते। विदेश मंत्री डॉ एस जयशंकरः श्रीलंका प्रवासक्रमे श्रीलंका देशीयं नेतृत्वं सम्मिलेत्। विदेश मंत्रिणः एषः प्रवासः भारतस्य नेबरहुड फर्स्ट इति नीतिं दर्शयति। इतः पूर्वं डॉ एस जयशंकरः कोलंबो इत्यत्र सम्प्राप्य स्वचित्राणि प्रसारितवान्। सहैव असौ लिखितवान् यत् श्रीलङ्कादेशस्य उपपर्यटन मन्त्री रुवान् रणसिंघेः तदीयं दिव्यं स्वागतम् अकरोत्। विदेशमन्त्रिणः एषः प्रवासः विविधैः कारणैः विशिष्टः कथ्यमानः अस्ति। एतस्मिन्नेव क्रमे श्रीलङ्कादेशे दितवाः इत्याख्यस्य चक्रवातस्य अनन्तरं साहाय्योद्धारार्थं समारब्धं सागरबन्धु इत्याख्यम् अभियानमपि उल्लेखनीयम् अस्ति इति। अरावली पर्वत श्रृंखलाम् आलक्ष्य देशे प्रवर्तमानं कोलाहलं चर्चाः च आलक्ष्य केन्द्रीय पर्यावरण मंत्री भूपेन्द्र यादवः स्पष्टकथनं प्रकाशितवान्। असौ उक्तवान् अरावली विषये भ्रमः प्रसार्यमाणः अस्ति। केचन 100 मीटर मितं पर्वतमालक्ष्य जनतायां भ्रमप्रसारणं कुर्वन्तः सन्ति। वस्तुतः 100 मीटर मितेन पर्वतेन अभिप्रायः अस्ति यत् पर्वतस्य शिखरात् भूमिं यावत् यत्र पर्वतस्य आधारः भूस्थितः वर्तते एतस्मिन् च समग्र संरचना अभिनिविष्टा अस्ति। भूपेन्द्र यादवः एतदपि उक्तवान् यत् प्रशासनम् एतत् सुनिश्चेतुं सर्वथा प्रतिबद्धमस्ति यत् एताः श्रृङ्खलाः सर्वदा हरिताः वृक्ष वनस्पतियुक्ताः च भवन्तु इति। 100 मीटर का अर्थ कुछ लोगों ने मीडिया में चैनल रील और यूट्यूब के माध्यम से एक भ्रम फैला दिया कि केवल 100 मीटर ऊंचाई है वो तो पर्वत होगा, बाकी पर्वत नहीं होगा। 100 मीटर का अर्थ है कि पर्वत के शिखर से लेकर न्यूनतम 100 मीटर होना चाहिए, पर्वत के शिखर से लेकर और धरातल तक। तो धरातल कहाँ माना जाएगा? तो उस जिले का जो पूरा धरातल होगा उसकी न्यूनतम हाइट उस धरातल को मानी जाएगी। कुछ लोग झूठ और भ्रम फैलाना चाहते हैं। हम लोग ये चाहते हैं कि अरावली का इकोलॉजी सिस्टम रहे। हमने ग्रीन अरावली वॉल, ग्रीन अरावली प्रोजेक्ट के विषय को शुरू किया है। स्वयं प्रधानमंत्री जी ने 2 बार दिल्ली के रिज में अरावली में वृक्षारोपण लगातार पिछले 2 एनवायरनमेंट डे में किया है। पिछले दिनों अरावली क्षेत्र की इकोलॉजी रेस्टोरेशन के लिए हमारे द्वारा लगातार वर्कशॉप की गई है। बल्कि इस निर्णय में भी उन्होंने जो ग्रीन अरावली प्रोजेक्ट है, ग्रीन अरावली प्रोजेक्ट में उसी को ग्रीनिंग करने का जोर दिया जाएगा जो अरावली का डिग्रेडेड फॉरेस्ट हो गया है और अवैध माइनिंग की गतिविधियों के कारण प्रभावित हुआ है। एतेन सहैव भूपेन्द्र यादवः उक्तवान् यत् एतस्मिन् प्रकरणे कांग्रेसदलं विपरीतमेव अनुसर्तुं यतमानमस्ति। अथ यदि कांग्रेसदलम् अरावली श्रृङ्खलाः आलक्ष्य वास्तविकरूपेण चिन्तितमस्ति तर्हि ते जानीयुः एव यत् एतत् प्रकरणं न्यायालयाधीनमस्ति। तस्मात् कांग्रेसदलेन न्यायालयः एव गन्तव्यः इति।
राजधान्यां दिल्ल्यां रक्षामन्त्रिणः राजनाथसिंहस्य समुपस्थित्यां रक्षानुसन्धानविकाससङ्घटनस्य अथ राष्ट्रियरक्षाविश्वविद्यालयस्य च मिथः एकस्मिन् महत्त्वपूर्णे सहयोगपरे अनुबन्धपत्रे हस्ताक्षरं जातम्। एतस्याः सहमत्याः उद्देश्यं शिक्षारक्षानुसन्धानक्षेत्रयोः परस्परं सम्पर्कवर्धनम् अथ सामरिकक्षमतानां दृढीकरणमस्ति इति। केन्द्रीय मंत्री नितिन गडकरी उक्तवान् यत् भविष्ये कृषकः केवलम् अन्नदाता एव न अपितु ऊर्जायाः उत्पादनस्य अपि माध्यमरूपः जायेत। अनेन हि ग्रामीणक्षेत्रेषु वृत्त्यवसराः अभिवृद्धाः भवेयुः। IIT बॉम्बे इत्येतस्यां संस्थायां टेक फेस्ट लेक्चर सीरीज इत्याख्यायां व्याख्यानशृङ्खलायां सम्बोधनं कर्तुम् असौ तत्र सम्प्राप्तः आसीत्। केन्द्रीय मंत्री तत्र कथितवान् यत् अनुसन्धानं नवाचारः प्राविधिक विकासः च देशम् आत्मनिर्भरं समृद्धं च कर्तुम् अत्यावश्यकानि सन्ति। असौ वैकल्पिकोर्जया बायोफ्यूल इत्येतेन हरितप्रविधिना च कृषकाणाम् आयवर्धनार्थम् अथ ग्रामीणार्थव्यवस्थायाः दृढीकरणार्थं च वचनविशेषं प्रकाशितवान्। भारतीय प्रैष दूरसञ्चारलेखा वित्तसेवा विभागेन गतदिने स्वीयः 51तमः स्थापनादिवसः आचरितः। एतस्मिन् अवसरे दिल्लीस्थिते मध्यप्रदेशभवने ऐषमः कम्युनिकेशन फाइनेंस समिट इत्येतत् सम्मेलनम् आयोजितं गतं, यत्र सम्बद्धस्य विभागस्य भूमिकाः उपलब्धयः च चर्चितं गताः। सम्मेलनावधौ महानियन्त्रकसञ्चारलेखा इत्येतस्मिन् पदासीना वन्दना गुप्ता इत्येषा उक्तवती यत् इयं हि विभागस्य न केवलम् 51 वर्षाणां प्राशासनिकयात्रा प्रत्युत भारतस्य दूरसञ्चारप्रैषक्षेत्राणां वित्तीयसुशासनस्य कथा अपि अस्ति इति। उत्तरमध्यवर्तिनि भारते घननीहारस्य स्थितिः प्रतिदिनं संवर्धमाना अस्ति। तावत् एतस्मिन् क्रमे ऋतुविज्ञानविभागेन संसूचितं यत् पूर्ववर्तिनि उत्तरप्रदेशे अथ बिहार झारखण्ड राज्ययोः शीतलहर्याः स्थितिः आगामिनि समये इतोपि अधिका भविष्यति। एतादृशीं स्थितिमवलोक्य विभागेन एतेभ्यः राज्येभ्यः नारङ्गवर्णीया सञ्चेतना प्रकाशिता। तत्रैव जम्मूकश्मीर हिमाचलप्रदेशोत्तराखण्ड राज्येषु हिमपातः प्रवर्तमानः अस्ति। महिला क्रिकेट प्रतियोगितायां भारत श्रीलंका देशयोः मिथः द्वितीया T20 श्रृङ्खलागता स्पर्धा विशाखापत्तने अद्य भवेत्। तावत् पञ्चस्पर्धान्वितायां श्रृङ्खलायाम् एतस्यां भारतम् 1-0 इत्यङ्कैः अग्रेसरमस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।